वामनस्तोत्रम् ॐ श्रीशैलि प्रणतोऽस्मि नित्यम् श्रीवामनस्तोत्रम् हे मातृशिखराकारं स्फटिकसन्निभं पूर्णचन्द्राणिभं देवं विबुधं ब्राह्मणं स्मरेत् ए मन्त्रिशिखर आकारं शुद्धस्फटिकसन्निभं ओळसंदानिभं देवं जीवजं नामनं स्मरेत् स्वद्मासनसन्देवेशं चन्द्रमण्डलमत्यगं कटिकोटी सम प्रभर्यकोटिप्रीकाशम चंद्रकोटीशीतल चंद्रमंडलमध्यस्त विष्णुच्युत श्रीवत्स कौस्तुस्क दिव्यरत्न विभूषित पीतांबरधर देवं

सममनं सुः साधका न प्रयच्छन्त मन्नपानमनोत्तमं ब्राह्मे मुहूर्ते सुत्थाय ध्यायदेव मधोक्षजम् अतिसुविमलनं गात्रं रुक्मपात्र समन्नगम् सु शु, सुलनितदधिखण्डं पाणिना दक्षिणेन च बामहस्ते दधानं तरति सकल दुःखात् वामनं भाव वेदन्नादेव च पुरस्तादन्नमाप्नोति पुनरावर्तिवर्जितम् आयुरारोग्यमयीश्वर्यं लभते सान्नसंवदः इदं स्तोत्रं पठेद्यस्तो रातःकाले द्विषोत्तमः अक्रेशा नंद सिद्ध्यरधम ज्ञान सिद्ध्यरथने वचा अभ्रासम सुख यज्ञों गोविंदे सतकोपीना पीत विष्णा मायान्ते मो ब्राह्मणो ब्रह्मतानि अध्यास्यम सुभ्रयज्ञो भविते सत्कौपीता कृष्णजीनाः सत्कौपीना पीतकृष्णजिनश्री क्षत्रिय दण्डी मुण्डरीकायताक्ष या देो वा मनो ब्रह्मचारे अजिन दंड कमंडल मे कलाचि पवन वमनमूर्त मित जगया निगम नमः श्री श्रीभूमिशत दिव्यं मुक्ता मणिविभोषिदं नमः मे वामनं मुक्ति भुक्ति मुक्तिफलप्रदं ब्राह्मणो बुद्धिदाता च रैस्तो वामनस्मृतः वामनस्तारको भाभ्यां वामनाय नमो नमः वामनो बुद्धिदाता च द्रव्यस्तो वामना स्मितः वामनास्थानको भाभ्यां वामनालय नमो नमः कहि न वा च बुद्ध्यात्मना वा प्रकृते स्वभाव परो मि यज्ञात् सकनं परस्मि नारायण आमर्पया शरीर वचन से मन इंद्रियों से बुद्धि व सत्यादि सभी स्वभाव से जो जो करूं मैं प्रभु को समर्पण जो जो किया हूं प्रभु को समर्पण श्री नारायण को ही सभी समर्पण श्रीमन नारायण